ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरादेवी नमः। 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 ॐ ऐं ह्रीं
देवी नमः। ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरा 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 देवी नमः।
देवी नमः। ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरा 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 देवी नमः।
ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरादेवी नमः। ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरादेवी नमः। ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरादेवी नमः। ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरादेवी नमः। ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरादेवी नमः। ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरादेवी नमः। ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरादेवी नमः। ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरादेवी नमः। ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरादेवी नमः। ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरादेवी नमः। ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरादेवी नमः। ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरादेवी नमः। ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरादेवी नमः। ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरादेवी नमः। ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरादेवी नमः। ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरादेवी नमः। ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरादेवी नमः। ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरादेवी नमः। ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरादेवी नमः। ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरादेवी नमः। ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरादेवी नमः। ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरादेवी नमः। ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरादेवी नमः। ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरादेवी नमः। ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरादेवी नमः। ॐ ऐं
ह्रीं श्रीं प्रत्यङ्गिरादेवी नमः। ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरादेवी नमः। ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरादेवी नमः। ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरादेवी नमः। ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरादेवी नमः। ॐ ऐं ह्रीं श्रीं प्रत्यङ्गिरादेवी नमः।